प्राधान्येन द्वितीय तृतीय अध्यायेषु सर्वे तत्वविषयाः समगता भवन्ति। अवशिष्टैः अध्यायैः साधनादिकं दर्शितम्। अनेकैः व्याख्यातत्वात् गीताशास्त्रस्य केचन शब्दाः विशेषेण विचार्याः शास्त्रार्थाय। पूर्वत्र साङ्ख्यादिशब्दाः विवेचनीयाः इति उक्ताः, तत्र साङ्ख्ययोगो विचारितो। इदानीं क्रमप्राप्तो कर्मज्ञानशब्दो विचार्येते। एतेषां विचारणेन शास्त्रार्थाः सुखाय कल्पते इति। अन्यच्च कारणं पण्डितानामपि अत्र विप्रतिपत्तिरस्ति, कर्मशब्दवाच्यं ज्ञानशब्दवाच्यं किमिति। शास्त्रे अस्मिन् कर्मशब्दवाच्यं इह किम्, किं शास्त्रीयानि कर्माणि ज्ञानिभिः कर्तव्यानि न वा, यदापि तैः तानि क्रियन्ते तदा कथं क्रियन्ते, ज्ञानकर्मणोः सम्बन्धः कीदृशः, कर्म च कया प्रणालिकया ज्ञानस्य उपकरोति इत्यादि विषयेषु। कर्मशब्दः तावत् लोके क्रियासामान्यवाचि। अत्रापि भगवद्गीतास्वपि नहि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृतो शरीरयात्रापचते न प्रसिद्ध्येत कर्मणः, नहि देहभृताशक्यं त्यक्तुं कर्माण्यशेषतः इति क्रियामात्रं कर्मशब्देन व्यपदिष्टम्। नहि अकर्तृतन्त्रे स्वाभाविके श्वासोच्छ्वासादिरूपे कर्मणि कर्तव्याकर्तव्यचिन्ता भवति, तस्मात् क्रियामात्ररूपे कर्मणि चोदनाप्रवृत्तिः न भवति। यत्र तु पुरुषतन्त्राप्रवृत्तिः तत्र इदमुपदिश्यते, यश्शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् इति। स्वेच्छाप्रवृत्तिः यद्वर्तते तद् ऐहिकफलाय न कल्पते, आमुषिकफलाय अपि नैव कल्पते। अत एव भगवता एवमुक्तं ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुं यः अर्हसि इति। नित्यनैमित्तिकं कर्म ईश्वरार्पणबुद्ध्या अनुष्ठेयं, तदा चित्तशुद्धिद्वारेण ज्ञानस्य उपकरोति कर्म। ज्ञानिनां नित्यं कर्म अनुष्ठितं नैव शक्यते कर्तृत्वबुद्ध्यभावात्। यत्र पुरुषतन्त्राप्रवृत्तिः तत्र शक्यते, तेषां पुरुषतन्त्राप्रवृत्तिः नास्ति। स्वाभाविके कर्मणि चोदनाप्रवृत्तिः नैव भवति, तस्मात् तदपि न कर्म कर्तृत्वबुद्ध्यभावात्। यद्यपि तैः अनुष्ठीयन्ते तत् केवलं चेष्टामात्रं तावदेव, तदपि अस्माकं दृष्ट्या। इदानीं ज्ञानशब्दः विचार्यः। अस्मिन् शास्त्रे आत्मानात्मानो विविच्य येन ज्ञायेते तदेव मुख्यवृत्त्या ज्ञानं नाम सर्वज्ञेयविषयत्वात्। तदेव च उत्तमं ज्ञानं यदः भगवान् कृष्णः, क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ञानं मतं मम परं भूयः प्रमुख्यामि ज्ञानानां ज्ञानोत्तमम् इति। तत्र क्षेत्रक्षेत्रज्ञयोर्ज्ञानमित्यत्र भाष्यमेवमस्ति, यस्मात् क्षेत्रक्षेत्रज्ञेश्वरयाथात्म्यव्यतिरेकेण न ज्ञानगोचरम् अन्यदवशिष्टमस्ति, तस्मात् क्षेत्रक्षेत्रज्ञयोः ज्ञेयभूतयोः यज्ज्ञानं क्षेत्रक्षेत्रज्ञौ येन ज्ञानेन विषयीक्रियेते तज्ज्ञानं सम्यक् ज्ञानमिति मतम्। इदमेव ज्ञानं बुद्धिशब्देन गीतासु उपदिष्टं तृतीयाध्याये, ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव इत्यत्र। यद्यपि ज्ञानशब्दः प्राधान्येन सम्यक् ज्ञानार्थकः, तथापि ज्ञानसाधनानि ज्ञानशब्दवाच्यानि भक्त्यावृत्त्या ज्ञानं प्रति अनुष्ठीयमानानि ज्ञानशब्दार्हाणि भवन्ति। त्रयोदशाध्याये अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जमम् आचार्योपासनञ्चैवास्थैर्यमात्मविनिग्रहः इत्यारभ्य अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनं एतज्ज्ञानमिति प्रोक्तम् अज्ञानम् इदतोऽन्यथा इत्यन्तेन श्लोकेन ज्ञायते। तत्र ज्ञानसाधनानि ये सन्ति तानि अपि ज्ञानशब्दार्हाणि भवन्ति इति। सम्यक् ज्ञानं नाम न केवलं शास्त्रार्थज्ञानं, किं तर्हि एतदेव अनुभवपर्यन्तम् इत्यभिप्राय आविष्करणाय विज्ञानशब्दोऽपि तत्र तत्र प्रयुज्यते अस्मिन् शास्त्रे। यत्र मोक्षः फलत्वेन उपन्यस्यते तत्र केवलोऽपि ज्ञानशब्दः, अनुभवपर्यन्तज्ञानार्थक एव विज्ञानपर्याः इति ग्राह्यम्। ज्ञानविज्ञानशब्दौ सह प्रयुज्येते तत्र ज्ञानशब्दः शास्त्रजनितपरोक्षज्ञानमात्रविषयः, विज्ञानशब्दस्थो अनुभवपर्यन्तज्ञानविषयः इति विवेक्तव्यम्।